नारायणं नमस्कृत्या नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासा ततो जयमुदीरयेत्। ॐ श्रीगोपालनन्दनाय नमः। ध्यायामि ध्यानार्थे, तुलसीपत्रं समर्पयामि। पादयोः पाद्यं, हस्तयोः अर्घ्यं, मुखे आचमनीयं, सर्वाङ्गे स्नानीयं जलं समर्पयामि। श्रीगोपालनन्दनाय नमः। पयादि पृथक् पृथक् स्नानां प्रथमं पयस्नानां। ॐ पायाः पृथिव्यां, पाया ओखाधिकुपायो दिव्यान्तारिक्षे, पायोधाः पायशवातीः प्रादिशाः सन्तु महिजाम्मा। भगवते श्रीगोपालनन्दनाय नमः। पयस्नानं समर्पयामि, पयस्नानान्ते शुद्धोदकस्नानं समर्पयामि, शुद्धोदकस्नानान्ते याचमनीयं जलं समर्पयामि। दधिष्णानाम् ॐ दाधिकराभिणो आकारिखान्दिषणो रसवसीयब्बाजीनः सूराभीनो मुखाकारत्प्राण आयुगुङ्खितारिखाता। भगवते श्रीगोपालनन्दनाय नमः। दधिष्णानं समर्पयामि, दधिष्णानान्ते शुद्धोदकस्नानं समर्पयामि, शुद्धोदकस्नानान्ते याचमनीयं जलं समर्पयामि। घृतस्नानाम् ॐ घृतां मे मिक्षे घृतामसि याजो निर्घृते श्रितो घृतामसि याधाम आनुखुवाधामा वहामादाय स्वस्वाहा घृतां मृगाभुक्षीयवियाम। भगवते श्रीगोपालनन्दनाय नमः। घृतस्नानं समर्पयामि, घृतस्नानान्ते शुद्धोदकस्नानं समर्पयामि, शुद्धोदकस्नानान्ते याचमनीयं जलं समर्पयामि। शर्करास्नानाम् ॐ अपाग्गुङ्रसा मधुवाया सग्गुं सूर्जे शान्तगुं समाहितम् अपाग्गुङ्रसतियाजो रासस्ताम्बो गृह्णामित्तमामुपाया मा गृहीतोऽसीन्द्राय तव जुष्टां गृह्णां मे खाते जो नीरेन्द्राय तव जुष्टतमाम्। शर्करास्नानं समर्पयामि, शर्करास्नानान्ते शुद्धोदकस्नानं समर्पयामि, शुद्धोदकस्नानान्ते याचमनीयं जलं समर्पयामि। भगवते श्रीगोपालनन्दनाय नमः। मधुस्नानाम् ॐ माधुवातारिताय ते माधुक्षरन्ति सिन्धवः माधवेर्नः सन्तोखधीः। भगवते श्रीगोपालनन्दनाय नमः। मधुस्नानं समर्पयामि, मधुस्नानान्ते शुद्धोदकस्नानं समर्पयामि, शुद्धोदकस्नानान्ते याचमनीयं जलं समर्पयामि। पञ्चामृतस्नानाम् ॐ ऊर्क्ष मे सूनृता च मे पायश्च मे रसश्च मे घृतं च मे माधु च मे शक्तिश्च मे सपेतिश्च मे कृकश्च मे वृष्टिश्च मे जयितरं च म औद्भिदियं च मे जज्ञेन कल्पन्ताम्। श्रीगोपालनन्दनाय नमः। पञ्चामृतस्नानं समर्पयामि, पञ्चामृतस्नानान्ते शुद्धोदकस्नानं समर्पयामि। ॐ शुद्धावालः सर्वाशुद्धावालो मणिवालस्त अश्विनः श्वेतः श्वेताक्षोरुणस्ते रुद्राय पशुपतये कर्णाजामा अवलिप्ता रौद्रानभोरूपाः वार्जन्याः। भगवते श्रीगोपालनन्दनाय नमः। शुद्धोदकस्नानं समर्पयामि, अथ महाभिषेकः।